श्रीमहाकालसहस्रनामस्तोत्रम्। ॐ श्रीगणेशाय नमः। ॐ नमश्चण्डिकायै। ॐ ईश्वर उवाच। अधुना देवि वक्ष्यामि सहस्रनाममुत्तमं महाकालस्य देवेशी स्तोत्रं परमदुर्लभं सारासारतरं देवी पवित्राणां च पावनं गुह्यानामपि गुप्तं च सर्वश्रेयस्करं परं सारस्वतप्रदं चैव शत्रुनाशकरं परं सर्वसम्पत्प्रदं चैव महारोगनिबर्हणं महोत्पातप्रशमनं मूलविद्यामनोहरम्। अस्य श्रीमहाकालसहस्रनाममहास्तोत्रमन्त्रस्य दक्षिणाकऋषिः विराट्छन्दः श्रीकालीसहितो महाकालो देवता हुं बीजं ह्रीं शक्तिः स्वाहा कीलकं धर्मार्थकाममोक्षार्थे जपे पाठे विनियोगः। अथ ध्यानम्। श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्तृका वामे शूलं खट्वाङ्गदक्षिणे भुजङ्गभूषिताङ्गोऽपि भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्याव्यवस्थितः विपरीतरतां तत्र कलिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम्। एवं भक्त्या जपेद्देवी सर्वसिद्धिप्रजायते। इति ध्यानम्। अथ सहस्रनामस्तोत्रम्। ॐ महाकालो भैरवेशो भैरवो भीमविक्रमः श्मशानशायि मासांशी भस्मोद्धूलितविग्रहः कपालधारी मुण्डेशी शूलधारी त्रिलोचनः एकनेत्रो विरूपाक्षो स्वरूपाक्षो जितेन्द्रियः विकरालः कालरूपो नागरूपधरो शिवः कालीप्रियो करालाक्षो विश्वरूपश्च शत्रुजित् रुद्रेश्वरो विघ्ननाशो भयनाशः प्रभाकरः त्रिलोकेशो दक्षरूपो शान्तो शान्तजनप्रियः उग्रः कपाली कौमारी शत्रुनाशकरो मृडः शिपिविष्टो विश्वनाथो स्वामीशो नीललोहितः गङ्गाधरो ललटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः मृडो पशुपतिर्देवो महादेवो व्ययो हरिः पुष्पदन्तो भिदव्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्षः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः वमदेवो महदेवः महापरिवृढो दृढः विश्वरूपो विरूपाक्षो वागीशस्तुतिमन्थरः दर्शः पिनाकी खट्वाङ्गी चित्रवेशश्चिरन्तनः मनोहरो महत्यागी शिरोब्रह्मोऽङ्गधूर्जटिः कालकालः कृत्तिवासाः सुभगो प्राणवात्मनः नागचूडो सुचक्षोषु दुर्वासा स्मरशासनः दृढायुधस्कन्दगुरुः परमेष्ठी परायणः त्रिलोचनो ज्वलन्नेत्रो त्रिशिखी च त्रिलोकपात् विशलाक्षो मृगेन्द्रास्य सुरथः सूर्यतापनः धर्मधामक्षमाक्षेत्रो भगवान् भगहा तथा उग्रः पशुपतिस्तार्क्ष्यः प्रियभर्ता प्रियन्वदः दाता दयाकरो दक्षः कर्पदी काममर्दनः लोककर्ता भूतपतिः महाकर्मा महोषधिः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः नीतिः सुनीतिः शुद्धात्मा सोमः सोमरतः सुधीः सोमपो मृतपः सौम्यौ मोहहारे महाद्युतिः लोककारो वेदकारः सूत्रकारः सनातनः महर्षिः कपिलाचार्यः विश्वदीप्तिर्विलोचनः पिनाकपाणिर्भूदेवः स्वस्तिकृत्स्वस्तिदायकः धात्रीदामकरः सर्वः सर्वज्ञः सर्वगोचरः। शाखो विशाखो गोशाखः शिवानेकः क्रतूत्तमः। गङ्गोद्भवोदको भव्यः पुष्कलस्थपतिप्रियः। विजितात्मा विधेयात्मा भूतभावनसरथिः। भस्मप्रियो भस्मशायी कामी कान्तः कृतागमः। क्षमायुक्तो निवृतात्मा धर्मयुक्तः सदाशिवः। चतुर्मुखश्चतुर्बाहुः सर्वावासो दुरासदः। दुर्लभो दुर्गमो दुर्गः सर्वायुधविशारदः। शुभाङ्गो योगसारङ्गो जगदीशो जनार्दनः। भस्मशुद्धिकरो मेरुरोलम्बी शुद्धविग्रहः। हिरण्यरेतास्तरणिर्भस्माङ्गो भस्मरूपधृक्। महारुधो महागर्तः सिद्धवृन्दारविन्दतः। अमृतेशोऽमृतवपुः दण्डो दमयितादमः। तपस्वी तारको धीमान् प्रधानप्रभवो व्ययः। राहुः सूर्यः शनिः केतु विरामो विद्रुमच्छविः। भक्तिगम्यः परब्रह्म परमात्मा जगत्प्रभुः। सर्वकामावलम्बश्च मङ्गल्यो मङ्गलावृतः। महातपा दीर्घतपास्थविष्ठस्थविरो ध्रुवः। अहत्संवत्सरो व्याप्तिः प्रणामः परमस्तपः। संवत्सकरो मन्त्रः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धो महारेता महाबलः। योगयोग्यो महादेवः सर्वादिसिद्धिरग्निदः। वसुर्वसुमनाः सत्यः सर्वपापहरो मृडः। अमृतः शाश्वतः शान्तो वीणाहस्तः प्रतापवान्। कमण्डलुधरो दर्वी वेदाङ्गो वेदविन्मुनिः। भ्राजिष्णुर्भोजनं भोक्ता लोकनेत्रः पुरन्दरः। अतीन्द्रियो महामायः सर्वावस्थाश्चतुष्पथः। कालयोगी महायोगी महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो भूतचारी पुरन्दरः। निशाचरः प्रेतचारी भूतपो योगिनीपतिः। दैत्यप्रियो नृत्तचित्तः दैत्यानाशकरोपरः। दुर्लभो दुर्जयशश्चत्रुबलजिद्बलवत्सखः। प्रेजश्वरः कलानाथो शेषशायी विलोचनः। उन्मत्तनेत्रः कपिलो धूसरो धूम्रलोचनः। रक्तप्रियो रक्तनेत्रः वक्रतुण्डपितावशी। भूतेशो भूतनाथश्च भूतभैरवपालकः। प्रेतालयः प्रेतभूमिपालको रक्षकप्रियः। रावस्थो वा चितास्थो वा चिताधूम्रप्रपालकः। यक्षेशो यक्षराट्गुह्यो यक्षभैरवसेवितः। यज्ञकर्ता च यज्ञेशो यज्ञसुन्दरपालकः। देवदत्तस्वरूपात्मा देवानां प्रियकारकः। भूतेश्वरो भूतदेहो भूतनाथसुखाश्रयः। आकाशगामी भ्राजिष्णुर्देवो मानुषभक्षकः। इष्टो विशिष्टशिष्टेष्टः शरभः शलभो धनुः। अपान्निधिरधिष्ठानो विजयो जलकालवित्। प्रतिष्ठितप्रमाणज्ञो हिरण्यकवचो हरिः। विमोचिताः सुरगणः विद्येशो विद्युताश्रितः। बलरूपो बलोन्माथि विहितं गुहरो गुहः। करणं कारणं कर्ता सर्वबन्धविमोचितः। व्यवसायो व्यवस्थानस्वानन्दो जगदादृतः। दुर्लभो ललितो विश्वो भावात्मात्मनि संस्थितः। वीरेश्वरो वीरभद्र वीरासनविधिर्विराट्। वीरचूडामणिर्वेत्ता तीव्रानन्दो नटीश्वरः। मज्जाधरत्रिशूलाङ्कशिपिविष्टः शिवाश्रयः। वालखिल्यो माहश्चर्यो तिङ्माशुर्बलिभित्खगः। अभिरामः शरण्यश्च ब्रह्मण्यश्च सुधामराट्। मघवा कौशिको धीमान् विरामः सर्वशासनः। ललाटाक्ष पिङ्गदेहः सर्वसंसारचक्रभृत्। अमोघदण्डो मध्यस्थो हिरण्यब्रह्मवर्चसी। परमार्थः परपदः शम्भरो व्यग्रकोपरः। रविर्विरोचनस्कन्धः शास्ता वैवस्वतो यमः। भक्तिरुन्नतकीर्तिश्च शान्तरागः पराजयः। कैलसपतिकावर्णः सवितारविलोचनः सूर्यः तपःशशीनाथो दिननाथः प्रतापवान्। भीषणो भारक्रान्तश्च महाग्रो विश्वरूपधृक् अक्रूरः क्रूररूपश्व कमनीयः कलानिधिः। नित्यं नियतकल्याणः पुण्यश्रवणकीर्तनः दुरामेध्यो विश्वसहो ध्येयो दुःस्वप्ननाशनः। उत्तारको दुष्कृतः दुर्विशो विहरोदयः मतादिभूर्भवो लक्ष्मीः किरीटी त्रिशदाधिपः। विश्वगोप्ता विश्वकर्ता सुवीरो रुचिराङ्गदः पद्ममेरुः पद्मगर्भः विश्वगर्भो विचक्षणः। परावरज्ञो वीरेशः सुमुखः सुमुखास्वतः देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवादिदेवो देवेशो देवासुरमहेश्वरः सर्वदेवमयोचिन्त्यो देवतान्तः समुद्भवः। ईड्यो नीशः सुव्यग्रो देवसिंहो दयाकरः। नन्दी नन्दीश्वरो नग्नो नम्रो व्रतधरः शुचिः। लिङ्गाध्यक्षः सुराध्यक्षो युगरूपो युगावहः। स्ववशस्वर्गतास्वर्य सारस्वतमहास्वतः। सर्वभूतमहाम्भोदः सर्वभूतमहेश्वरः। श्मशाननिलयस्त्वष्टा केतुरप्रतिमाकृतिः। लोकोत्तरस्फुटालोकस्त्र्यम्बको नगभूषणः। अन्धकारसुखद्वेष्टिर्विष्मुको धर्मपातनः। वीतदोषत्रयगुणैर्दक्षारीपूतदन्तभिद्। धूर्जटिः खण्डपरशुः रागाङ्गो विमृडो नरः। पूर्णः पूरयिताः पुण्यः सुकुमारः सुलोचनः। बान्धवो बन्धुकर्मा च स्वबन्धनविमोचकः। सयज्ञारिः सकामारिः महादंष्ट्रः ससायुधः। बहुस्वनिन्दितः शर्वः शङ्करः शम्बरोधरः। अमरेशो महादेवो विश्वरूपः सुरारिहा। निवृत्तिश्चाहिर्बुन्ध्यश्चेकितानो हरिस्तथा। प्रजैकपार्श्वः कापाली त्रिरङ्कुरं जिताशिषः। धन्वन्तरी धूम्रकेतुस्कन्दो वैश्रवणस्तथा। दाता शक्तश्वविष्णुश्च मित्रस्त्वष्टा ध्रुवो वसुः। प्रभोग्रः सर्वगो वयुरनामसहितो रविः। उदयश्च विधाता च मान्धाता भूतभावनः। अतितीक्ष्णश्च वागीशः सर्वकामगुणावहः। पद्मवक्त्रो महाचक्रः चन्द्रवक्त्रो मनोरमः। बलवान् चैव शान्तश्च पुराणः पुण्यचैचुरी। कुरुकर्ता कालरूपी कुरुभूतो महेश्वरः। सर्वेशानो दर्भशायी सर्वेषां प्राणिनां पतिः। देवदेवमुखासक्तः सदसत्सर्वरत्नजित्। कैलासशिखरारूढः हिमवद्गिरिसंश्रयः। कुलाहरिकुलोकर्ता बहुबीजो बहुप्रदः। वाणिज्यवर्धनो वृद्धो नकुलश्च दरच्छदः। सारग्रीवो महाराज रलोलश्च महौषधः। सिद्धार्थकारी सिद्धार्थच्छन्दो व्याकरणस्तथा। सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः। प्रभावात्मा जगत्कर्ता ताली लोकहितस्तरुः। सारङ्गो न च वक्त्राङ्गः केतुमली स्वभावनः। भूताशयो भूतपतिरहोरात्रिर्मुनिन्दितः। वासवः सर्वभूतानां निलयश्च विभूर्भुवः। अमोघो सङ्गतो ज्याश्वो योजना प्राणधारणः। धृतिमान् धर्मधृग्दक्षः संस्कृतश्च युगाधिपः। गोपालो गोयुधिग्राह्यो गोचर्मवसनो हरः। हिरण्यबाहुश्च तथा गुरुपालप्रवेशितः। प्रतिष्ठायो महाहर्षो जितकामो जितेन्द्रियः। गान्धारश्च सुरालश्च तपः कर्मरतिर्वरः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः। महाकेतुर्धनुर्धाता नैकतालश्चराचरः। अवेदनीय आवेशः सर्वगन्धः सुखावहः। तोरणो स्थूरणो वायुः परिधावति चैकतः। संयोगो वर्धनो वृद्धो महावृद्धो गणाधिपः। वसुरावर्धनो वृद्धो नित्यश्रेष्ठो महापथः। शिरोहारी विमर्शी च सर्वलक्षणलक्षितः। अक्षरा चाक्षरो योगी सर्वयोगी महाबलः। समाप्राया समाप्राय तीर्थवेदो महाद्युतिः। निर्जीवो जीवनो मन्दो निन्दो वटुककर्कशः। रत्नप्रभूतो रत्नाङ्गो महार्णवनिनादभृत्। मूलो विशाखो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः। आरोहणो निरोहश्च शैलहारी महातपाः। मीनकल्पो महाकल्पो योगायुगहरो हरिः। युगरूपो महारूपः पवनो गह।